गणेशपुराणं क्रीडाखण्ड सप्तविंशोऽध्यायः साम्बस्य दुराचरणम्। व्यास उवाच पूर्वजन्मनि व्याधोऽसौ क आसीत् राक्षसोऽपि सः किं शीलं किं समाचार स्तन्ममाचक्ष्वनाभि च अनुष्ठानं कृतं तेन वामनेन कथं प्रभो कथं तस्मै वरो दत्तो गजाननस्वरूपिणा लोको गणेशस्य कथं तदन्यत्र तिष्ठति कथं शमी प्रिया तस्य सर्वमेतद्वदाशु मे। क उवाच शृणु वक्ष्यामि ते सर्वं यद्यत् पृष्टं त्वया मुने राजासीत् पूर्वजनुषि स व्याधो वेदपारगः सर्वशास्त्रप्रवक्ता च सर्वलक्षणलक्षितः यज्वा विनीतो ह्रीमांश्च देवतातिथिपूजकः गजाश्वरथपत्नीनां संख्या यस्य न विद्यते दाता शूरश्च मेधावी समृद्धो भगवानिव ध्वजश्च शत्रुजिद्यस्य प्रधानो बुद्धिमत्तरो यतो धरीकृतकाव्यो गिरां पतिरभिस्फुटम् यौ तौ क्षितितले जेतुं समर्थो शस्त्रतेजसा पत्नी सुलक्षणास्यासीन् नाम्ना च मदनावती पतिव्रता धर्मशीला सुमुखी सर्ववेदिनी न तया सदृशी काचित् त्रिषु लोकेषु कामिनी दीनानाथ वृद्धजने कृपालो रतिष्वपि यजतोर्ददतोरेव रतयो पूजने सता तयोर्वृत्तेन तुतुषुः पौराजनपदजनाः अमित्र अपि गृह्णन्ते षड्गुणान् साधु सम्मता एवं स पुष्य कीर्तिसं शशास पृथिवीमिमां बहुसंवत्सरं दैवात् कालधर्मम् उपेयवान् मरिष्यमाणश्चक्रे सो गोसहस्रं यथाविधि मगादानान्यपि ददौ दशाष्टौ चेतराणि च मृतेऽस्मिन् नगरी सर्वा शुशोच नृपतिं तदा अपुत्रत्वात् सैवास्य पत्नी सह गतिं यया मन्त्रिणो सर्वसंस्कारान् कारयामास तुर्द्विजैः एकादशाहे दददोर्नानादानानि भक्तितः गते मासे मत्त्रयतो राज्याहं कुलजं नरं धीमन्तं सत्त्वसम्पन्नं शूरं सत्ये पराक्रमम् धुर्धर्षस्य सुतं तस्य दायादस्य महाबलं क्षेत्रजं साम्यनामानं राज्ञा शिष्टं च तावुभो अमात्यौ निश्चयं कृत्वा राज्यं दातुं तु तस्यः पौरजान पदान् सर्वान्
ब्राह्मणान् परिपृच्छ च शुभे मुहूर्ते लग्ने च नानासंभारसञ्चयैः कारयामास तुर्भावभिषेकं द्विजैः सह। मुनिरुवाच कथं क्षेत्रात् समुत्पन्नः किं जातीय पितामहः स साम्बस्तन्ममचक्ष्व सवम्योऽसि कृपानिधे। कवच दुर्धर्षेण कृतयत्नाः पुत्रार्थं बहुधा मुने न च जातः सुपुत्रोऽस्य दुष्टदैवयुतस्य तस्य पत्न्या प्रमदया कैवर्तासक्तचित्तया जनित सुमुहूर्ते स न ज्ञातो जारजस्त्विति। यावन्ति राजचिह्नानि तावन्ति तदतुश्चता निवेद्य कोशसहितं सर्वं राज्यं स राष्ट्रकम्। अमात्य पदनिष्ठौ तौ जातावास्तां यथा पुरा स राज्यं प्राप्य दुर्धर्ष सुतो मत्तश्रियाभवत्। स्त्रीमांसमदिरासक्तो मत्तो गज इवालसः दुराचाररतो नित्यं नयमार्गपराङ्मुखः। आदाय धनीनां सर्वधनं तान् निरवासयत् अपमानं चकाराशो ब्राह्मणानां सतामपि। बहिष्कार तान् सर्वान् वृत्तिमाच्छिद्य सान्ततिं शिष्टस्म प्रकृतिनीतिं न तद्वाक्यं समाददे। वारं वारं यदा तौ तं शिष्टस्म करुणायुता अमात्यौ स बबन्धाशो निगडाभ्यामृषान्वितः। शिक्षापयन्तौ पितरौ तस्य तं दुर्हृदं सुतं यत्प्रसादात् त्वया प्राप्तं राज्यं निहतकण्टकम्। विनिग्रहं कथं साध्योस्तयोस्त्वं कुरुषे कला अनादृत्य तु तद्वाक्यं पीयूषमिव पामर। शृङ्खलाभ्यां निबद्धौ तौ कारागारेऽध्यवासयत् अतिदुष्टो दुष्टबुद्धि नामाभूत् तत्सखानिशम्। तमेव सचिवं चक्रे दत्त्वाश्वं काञ्चनं गजं रत्नानि दिव्यवासांसे राङ्क्वास्तरणानि च। दासीदासान् असङ्ख्यातान् पाणान्यन्नं च नारिकं न करोत्यस्य वाक्यं यस्तस्य चेत्स्ये शिरोबलात्। इत्युक्त्वा सर्वलोकेषु साम्बोऽन्तःपुरमाययो इत्युक्त्वा सर्वलोकेषु साम्बोऽन्तःपुरमाययो। इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते 27तमोऽध्यायः।